वेंकटेशो वासुदेवः प्रद्युम्नो मितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपतिः कृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः रमानाथो महाभरता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादिना वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युतानन्दगोविन्दो विष्णुवेङ्कटनायकः सर्वदैवैकशरणं सर्वदैवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतिदं कीर्तितं यस्तविष्णोरमित्तेजसः त्रिकाले या पठे नित्यं पापं तस्य न विद्यते राजद्वारे पठेद घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्राणो निर्धनो धनवान् भवेत् रोगात् मुच्यते रोगात् बद्धमुच्यते बन्धनात् यद्यदिष्टतं लोके तत्प्राप्तो न संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुलोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यप्रदं सर्वमङ्गलकारकं मायावी परमानन्दं तक्त्या वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। श्रीवेङ्कटेशार्पणमस्तु।